कथं वाचालोऽपि प्रकटमणिमञ्जीरनिनदैः सदैवानन्दार्द्रान् विरचयति वाचं यमजनान्। प्रकृत्या ते शोणच्छविरपि च कामाक्षि चरणो मनीषा नैर्मल्यं कथमिव नृणां मांसलयते। चलतृष्णावीची परिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्तः परमशिववामाक्षि परवान्। तितीर्षुः कामाक्षि प्रचुरतरकर्माम्बुधिममुं कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते। विशुष्यन्त्यां प्रज्ञा सरिति दुरितग्रीष्मसमय प्रभावेण क्षीणे सति मम मनः केकिनिशुचा। त्वदीयः कामाक्षि स्फुरितचरणाम्भोधमहिमा नभो मासाटोपं न कपतिसुते किं न कुरुते। विनम्राणां चेतो भवनवलभीसीं निचरण प्रदीपे प्राकाश्यं दधति तव निर्धूततमसी। असीमा कामाक्षि स्वयमलघुदुष्कर्मलहरी विघूर्णन्ति शान्तिं शलभपरिपाटीव भजते। विराजन्ती शुक्तिः नखकिरणमुक्तामणिततेः विपत्पाथोराशो तरिरपि नराणां प्रणमताम्। त्वदीयः कामाक्षि ध्रुवमलघुवह्निः भववने मुनीनां ज्ञानाग्नेः अरणिरयमङ्क्रिः विजयते। समस्तैः संसेव्यः सततमपि कामाक्षि विभुतैः स्तुतो गन्धर्वस्त्री सुललितविपञ्ची कलरवैः। भवत्या बिन्दानो भवगिरिकुलं जृम्भिततमो बलद्रोही मातः चरणपुरुहूतो विजयते। वसन्तं भक्तानाम् अपि मनसि नित्यं परिलसद् घनच्छायापूर्णं शुचिमपि नृणां तापशमनं। नखेन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याः चरणमधिकाश्चर्यकरणम्। कवीन्द्राणां नानाभणिति गुणचित्रीकृतवचः प्रपञ्चव्यापार प्रकटनकला कौशलविधिः। अधः कुर्वन्नब्जं सनगभृगुमुख्यैः मुनिजनैः नमस्यः कामाक्ष्याः चरणपरमेष्टी विजयते। भवत्याः कामाक्षि स्फुरितपदपङ्केरुहभुवां परागाणां पूरैः परिहृतकलङ्कव्यतिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते। तव त्रस्तं पादान् किसलयम् अरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत्। जितानां कामाक्षि द्युतयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः। गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा कटाक्षार्कज्योतिः शमितममता बन्धतमसः। यतन्ते कामाक्षि प्रतिदिवसमन्तर्दृढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः। जडानामपि अम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्दक्ष्माभृद् घुमुघुमितसिन्धुप्रतिभटाः। प्रसन्नाः कामाक्षि प्रसभमधरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वाः भणितयः।
वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केळिगमने भवस्यैवानन्दं विदधदपि कामाक्षि चरणो भवत्यास्तद्रोहं भगवति किमेवं वितनुते यदत्यन्तं ताम्यति अलसगति वार्ता स्वपि शिवे तदेतत्कामाक्षि प्रकृतिमृदुलं ते पदयुगं किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं शूचिनिशिते मनोरङ्गे मत्के विबुधजनसम्मोदजननी सरागव्यासङ्गं सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षी प्रकटयतु लास्यप्रकरणं रणन्मञ्जीराते चरणयुगळी नर्तकवधूः परिष्कुर्वन्मातः पशुपतिकबद्धं चरणराट् पराचामृत्पद्मं परमभणितीनां च मकुटं भवाक्ये पादोधौ परिहरतु कामाक्षि ममतापराधीनत्वं मे परिमुषितपादो जमहिमा प्रसूनैः सम्पर्काद् अमरतरुणी कुन्तलभवैः अभीष्टानां दानात् अनिशमपि कामाक्षि नमताम् स्वसङ्गात् कङ्केळी प्रसवजनकत्वेन च शिवे त्रिधा दत्ते वार्तां सुरभिरिति पादो गिरिसुते महामोहस्तेन व्यतिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशं सरागस्योद्रेगान् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वातुङ्कारं विषयलहरीशालिकणिकां समास्वाद्यश्रान्तं हृदयशुकपोतं जननि मे कृपाजाले भाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वारुन्धीताः तव पदयुगी पञ्जरपुटे दुनानं कामाक्षि स्मरणलव मात्रेण जडिमज्वरप्रौढिं गूढस्थिति निगमनै कुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिरादन्विष्यन्तः तव चरणसिद्धौषधमिदं रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मथिततिमिराभ्यां नखरुचा निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सुराके राकेन्दु प्रतिनिधिमुखे पर्वतसुते चिरल्लभ्ये भक्त्या शमधनजनानां परिषदा मनोभृङ्गो मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षि त्रिपुरहरवामाक्षिरमतां शिवे संविद्रूपे शशिशकलचूडप्रियतमे शनैर्गत्यागत्यां जितसुरवरेभे गिरिसुते यतन्ते सन्तस्ते चरणनलिनालानयुगळे सदा बद्धुं चित्त प्रमदकरियूथं दृढतरं यशस्सूते मातः मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रथयते सतां पाशग्रन्थिं शिथिलयति किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणतिपरिपाटी चरणयोः मनीषां माहेन्द्रीं
कगुभमिव ते कामपि दशां प्रधत्ते कामाक्ष्याः चरणतरुणादित्यकिरणः यदीये सम्पर्के धृतरसमरन्दा कवयतां परिपाकं धत्ते परिमलवती सुक्तिनलिनी पुरामारारातिः पुरमजयदम्बस्तव शतैः प्रसन्नायां सत्यां त्वयि तुहिन शैलेन्द्रतनये अतस्ते कामाक्षी स्फुरतु तरसा कालसमये समायाते मातः मम मनसि पादाब्जयुगळं पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिराम् अन्ते भ्रान्तं कृतकरहितानां परिबृडे जनानाम् आनन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षी प्रतिदिनमहं नौमि विमलम् इतं यः कामाक्ष्याः चरणनलिनस्तोत्रशतकं जपे नित्यं भक्त्या निखिलजगदाह्लादजनकं स विश्वेषां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्वा भोगान् परिणमति चिद्रूपकलया इति श्रीमूककवि सार्वभौमकृतौ पञ्चशत्यां पादारविन्दशतकं सम्पूर्णम्।